सर्वेषां प्रति नमस्कारान् व्यवहरामि। वासरे रविवासरे वेदसंस्कृति संस्था पक्षतः आयोजित अत्र सनातनधर्म विषये अद्यतन कार्यक्रममस्ति। 20तम प्रवचनमस्ति। अस्तु, अत्र अस्माकं मध्ये प्रारम्भगीतं भारतमातरं प्रति वयं सप्ताहे सप्ताहे गायामः। भारतमातरं प्रति भक्तिप्रदर्शनार्थं वन्दे मातरम् इति वयं गायामः। अद्यतन कार्यक्रमे एका चिरञ्जीवी अस्माकं 10 दिन सम्भाषणशिबिरतः विद्यार्थिनी अपि दिव्या संतोष महोदया शिक्षा संस्कृतभारत्याः शिक्षा परीक्षा उत्तीर्णा अपि आसीत्। सा अत्र उपस्थिता अस्ति। महोदये, कृपया आगच्छन्तु, वन्दे मातरं गीतं गायन्तु। तदनन्तरं शुक्लांबरधरम् इत्यादि श्लोकाः अपि कृपया गायन्तु। धन्यवादः। नमस्कारः महोदय, सर्वेभ्यो नमस्कारः। वन्दे मातरम्, वन्दे मातरम्, सुजलां सुफलां मलयज शीतलां सस्यश्यामलां मातरम्, वन्दे मातरम्। शुभ्रज्योत्स्ना पुलकितयामिनी पुल्लकुसुमिता द्रुमदलशोभिनी सुहासिनी सुमधुरभाषिणी सुखदां वरदां मातरम्, वन्दे मातरम्, वन्दे मातरम्। प्रार्थना श्लोकाः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी, विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुरेव गतिः गुरु एव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरो परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम्, ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम्, आधारं सर्वविद्यानां हयग्रीवमुपास्महे, आधारं सर्वविद्यानां हयग्रीवमुपास्महे। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं, श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं, नमामि भगवत्पादं शङ्करं लोकशङ्करं, नमामि भगवत्पादं शङ्करं लोकशङ्करम्। शङ्करं शङ्कराचार्यं केशवं बादरायणं, शङ्करं शङ्कराचार्यं केशवं बादरायणं, सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः,
सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने। व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतंगमय। ॐ शान्ति शान्ति शान्तिः। मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। अस्तु, अत्युत्तमं महोदय, धन्यवादः। धन्यवादः महोदय। धन्यवादः। अस्तु, इदानीं पर्यन्तं महोदय आगतवान् वा? काप्रे महोदय न आगतवान्। भवतः श्लोकानि एकादश। अत्र श्लोकं नास्ति महोदय, तेलुगु माध्यम पद्यानि पद्यं शृणोतु। मया लिखितम् अत्र पद्यानि सन्ति। छन्दोबद्धानि वा छन्दोबद्धानि? अस्तु। आं महोदय, छन्दोबद्ध मया लिखितं छन्दोबद्ध वा? श्रीराम गुणधाम ఆరాధ్యము నీదు చరిత అభివినుతించన్ మారాములు తెలియుటకిక ఓ రామా శక్తి నిడుము ఒప్పుగ పలుకన్. ఇక్కడ తెలుగులో ఏ పద్యాలు ఏ కావ్యం ప్రారంభించినా సరే మొట్టమొదట శ్రీతో ప్రారంభించాలని మా నాన్నగారు అనేవారు. సో అందుకని ఇక్కడ శ్రీరామ మొదలు పెట్టాను. ఇట్లాగా వాల్మీకి రామాయణమే కాబట్టి శ్రీరామ గుణధామ ఆరాధ్యము నీదు చరిత అభివినుతింపన్, అంటే నీ చరిత్రని వినుతించాలి, ఆరాధించాలి అని. అయితే మారాములు తెలియుటకిక, మారాములు అంటే కిటుకులు, చిట్కాలు. మారాములు తెలియుటకిక ఓ రామా శక్తి నిడుము ఒప్పుగా పలుకన్. మళ్ళీ అట్లాగే నింటాదని ఏదో చెప్పేయడం కాదు, కాకుండా ఒప్పుగా వచ్చినటువంటి మాటని చక్కగా అందంగా చెప్పేలాగా శక్తి నాకు ఇయ్యి అని చెప్పి మొట్టమొదటి పద్యం అన్నమాట. తర్వాత రామాయణం దానిలోకి వెళ్తే, అంటే ఏం చేశానంటే నేను ఒక 25 పద్యాలు రాశాను. 25 పద్యాలు స్థాళీ పులాకు న్యాయంగా చేసినప్పుడు బాలకాండ మొత్తం వచ్చేలాగా చేశాను అన్నమాట. చేసినప్పుడు తర్వాత వెళ్ళాను చెంపకమాల పద్యం ఇది. దశరథ రాజభూషణుడు దానవ మానవ పూజనీయుడున్ దశ దిశలందు ధార్మిక అధార్మిక రీతులు చాటి చెప్పుచున్ యశమున్ అనన్య తేజము నయాచిత రీతిని పొందియుండియున్ యశమున కాకరమైన ఎట్టి సుపుత్రత లేక కుందుచున్. అంటే దశరథుడు బేసికల్లీ బాధపడుతున్నాడు, పిల్లలు పుత్రులు లేరని బాధపడుతున్నాడు అని చెప్పేసి అన్నమాట. అప్పుడు ఏం చేశాడు దశరథుడు అంటే, పూజ్య గురుల పిలిచి పూజాదులునరించి అశ్వమేధము చేయ ఆజ్ఞ పొంది యాజకులను ధర్మ రాజశేఖరులను విప్రుల వైశ్యుల విధిగా పిలిచి జనకాది బంధులన్ చరితార్థులను చేసి ఋషశృంగు వలన రుక్కు వినగ పుత్ర కామేష్టియన్ పుణ్యేష్ఠి గావించి
పొందే పాయసం ఇష్టి పురుషు వలన. ఇష్టి అంటే యజ్ఞము అని. యాగము యజ్ఞం. యజ్ఞము. పుత్ర కామేష్టియన్ పుణ్యేష్టి గావించి పొందే పాయసం ఇష్టి పురుషు వలన సిరులు కూర్చు ధర్మ శ్రీమతుల్ మువ్వురికి అంచితమగు రీతి పంచిపెట్టి రామ భరత నామ లక్ష్మణ శత్రుఘ్ను పుత్ర రత్నములను పొంది వెలయ అని. ఇక్కడ శీసమా శీర్షపద్యం ఇది. శీర్షపద్యం ఆకగలది పద్యమును. ఇక్కడ జనకాది బంధులన్ యాక్చువల్ గా వాల్మీకి రామాయణంలోనే ఉంది అది. అంటే ఇప్పుడు అప్పటికే బంధువుట్ట దశరథుడికి. నేను దీన్ని ఆశ్చర్యపోయి అందుకని డాక్యుమెంట్ చేయాలని రాశాను నేను అది. జనకాది బంధులను చరితార్థులను చేసి దానికి జనకుడిని కూడా పిలిచాడు దశరథుడు. అశ్వమేధ యాగం చేసినప్పుడు, అట్లాగే పుత్ర కామేష్టి యాగం చేసినప్పుడు పిలిచేటప్పుడు. రాఘవుండు పుట్టే రావణ దునుమంగా భరత లక్ష్మణులను బలము కాగా వెండి కపులు పుట్టే వేల్పుల వలనను దుష్ట రాక్షసులను దునుము హరియే. ఆ తర్వాత రాముడు వీళ్ళు నలుగురు అన్నదమ్ములు పుట్టిన తర్వాత ఈలోగా ప్యారలల్ గా అక్కడ దేవతల ద్వారా మన కపివీరులందరూ కూడా పుట్టారట అదే సమయంలో. తరువాత కొంచెం ముందుకెళ్తాను నేను, మళ్ళీ గురువుగారు వస్తే మనం ఆపాల్సి ఉంటుంది. అలాగే. తర్వాత విశ్వామిత్రుడు వచ్చాడు. వస్తే అక్కడ ఏంటంటే శ్రీరాముని శక్తి తలప ఆరాముని అర్భకుడన అరయగ తరమా ఓ రామా అనుచును భవ పారావారము దాటుట పరమశుభమ్మౌ. అంటే అక్కడ ముందుగానే చెప్పడం అనమాట. దశరథుడు రాముడు చిన్నపిల్లాడు ఏం పంపించంలే అంటున్నాడు కాబట్టి ఆ రాముని అర్భకుడన అరయగ తరమా ఓ రామాయ అనుచును భవ పారావారము దాటుట పరమ శుభమ్మౌ అని ఉపోద్ఘాతం ఇస్తున్నట్టుగా కందపద్యం రాశాను ఇక్కడ. తర్వాత వచ్చాడు విశ్వామిత్రుడు వచ్చాడు. పరమాత్మ రీతులు బాగుగా నెరిగిన కౌశిక రాజర్షి కదలి వచ్చి దశరథ భూజాని దానమడుగగను సవన రక్షణయను సాకు చూపి మారీచు వధసేయ శ్రీరామచంద్రుని తన తోడ పంపుట ధర్మమనగా విముఖుడై క్షితిపతి విజ్ఞప్తి చేసెను పసివాడు రాముని పంపజాలను అనగ గాధిజుడుగ్రుడై అలకదాల్చ గురువు కుంభజు బోధకు కుదుటపడగా 12 బాలుని పంపనుండ దివిజులెల్లరూ చేసిరి దివ్యనుతులు. ఇక్కడ రాముణ్ణి చివరికి పంపాలి అని చెప్పి ఒప్పుకున్నాడు. ఇక్కడ రికార్డ్ చేసింది ఏంటంటే అప్పటికి రాముడి వయసు 12 ఏళ్ళేట. వాల్మీకి రామాయణంలో అది క్లియర్ గా రాసింది. రాముడి వయసు 12 ఏళ్ళే ఇంకా అప్పటికి. రకమైన 12 ఏళ్ల పిల్లాన్ని తీసుకుని విశ్వామిత్రుడు వెళ్ళిపోయాడు. వెండియు విశ్వామిత్రుని కొండంత ధృతిని కనుగొని కోరిక మీరన్ మెండుగ భక్తిన్ శ్రీరాముండును తాపసి వెనుకను ముదమున నడువన్. తర్వాత జరిగింది విశ్వామిత్రుడికి అమ్మయ్య ఇప్పుడు నేను చేయదలుచుకొని చేస్తాను అని వెళ్ళాడు అనమాట. వెళ్ళిన తర్వాత ఇక్కడ చాలా వాల్మీకి రామాయణంలో అయితే ఈ శ్లోకం చాలా బాగా రాశారు వాల్మీకి. అదే తేటగీతిలో కొంచెం రాయాలని ప్రయత్నం చేశాను నేను. రామ లక్ష్మణులు ఇరువురు రమ్యముగను అంటే వాళ్ళు ఒక 10 క్రోసుల దూరం 6 క్రోసుల దూరం ప్రయాణం చేశారట. చేసిన తర్వాత వాళ్ళు పడుకున్నారు. పడుకుంటే విశ్వామిత్రుడు తెల్లవాళ్ళు పడుకోలేదు సార్. అక్కడ రామ లక్ష్మణులు ఇరువురు రమ్యముగను సూర్య చంద్రుల చందాన సుందరముగా ధనువుల ధరించి ధరణి యుద్ధారమునకు చనుచు నుండిరి కౌశికు వెనుక 6 క్రోసుల పాదయానమ్ము నొనరించి సరయూ నదీ తీర శాంతి పొందిరి ఆనంద చంద్రుడు ఆచమన మొనర్చ మంత్రాల బోధించి మంచి యగును అనియే విశ్వామిత్రుడు అతిబల బలయను ఆకలి దప్పుల నాపు విద్యలను ఒసగి నీ సములవనిలో లేరని ఆశీస్సులందించి హర్షముంద రామ లక్ష్మణుల్ తీరాన రాత్రియందు తృణము అవనియు
కౌశికు అనునయమ్ము. ఇక్కడ అన్నమాట ఉమ్, గడ్డి మీద పడుకున్నారు వాళ్ళు. గడ్డి నేల మీద ఉంది. అట్లాగే ఆ సమయంలో విశ్వామిత్రుడు ఎంతో ఆనందపడిపోయాట. పడిపోయి వాళ్ళకి కథలు చెప్పడం, పాటలు పాడడం అన్ని చేస్తున్నట్టు విశ్వామిత్రుడు. ఆ రకమైనటువంటి సమయంలో శయన సుఖమును కలిగింప సుప్తి నొంద. సుప్తి అంటే థర్డ్ లెవెల్ ఆఫ్ స్లీప్ అంటారు. తురీయావస్థ. కంప్లీట్ గా అసలు ఇంకేమంటారు, మనకి ప్రపంచం తెలియనటువంటి నిద్రావస్థ అంటారు దాన్ని. ఉమ్, ఆ ఉమ్, రకమైన అవస్థలోకి రాముడు లక్ష్మణుడు వెళ్ళిపోయారట. అప్పుడు భూమాత అనుకుందిట, ధన్యమయ్యను జన్మ అని ధరణి తలచే. వీళ్ళంతా పడుకున్నది నా మీద కదా ఉమ్, అని చెప్పి భూమాత ఉమ్, ఆనందపడిందట, చాలా ఆనందపడిందట భూమాత. ఉమ్. చూడండి, గురువు గారు ఏమైనా వచ్చారా? రాలేదు. ఇంకా రాలేదు. ఉమ్. అదన్నమాట. రాముణ్ణి నిద్రలేపే పద్యం అని రాశారంటే కౌసల్య సుప్రాది దానికి ఏమన్నా? లేదండి, అంటే ఉమ్, ఉమ్. ఏమైందంటే ఇప్పుడు ఈ స్థాళీ పులాక న్యాయంగా చేసేటప్పుడు అవును, కొన్ని ఆగిపోయాయి. చాలా చాలా తొందరగా ముగించడం జరిగింది అనమాట. అంటే మళ్ళీ అక్కడ మనకి స్పేస్ లేదని చెప్పి. अस्माकं मध्ये राजगोपालन् महोदयः अस्ति, महान् पुरुषः। महोदय, भवतः आरोग्यं कथमस्ति? राजगोपालन् महोदय वक्तुं शक्नोति वा? రాజగోపాలన్ అయ్యంగార్. బాగుందండి, బాగుంది, మీ రచన బాగుంది. శబ్దాలంకారం బాగుంది. బాగుంది, పద విన్యాసం కూడా బాగుంది. చాలా సంతోషం. లిఖితవాన్ భవాన్ ఉత్తమం లిఖితవాన్, ఉత్తమ రూపేణ లిఖితవాన్. అతి ఉత్తమ రూపేణ లిఖితవాన్. ధన్యవాదాలు. तथैव अस्माकं मध्ये कोऽपि भवत्याः कार्यक्रमाणि, भवतः काव्यानि, कवितानि किमपि अस्ति चेत् प्रति रविवासरे पञ्चनिमिषं पठामः, पञ्चनिमिषं आनन्दकुमार महोदय, भवान् संस्कृतमपि लिखितं शक्यते वा? संस्कृतश्लोकानि प्रयत्नं न कृतवान् महोदय इदानीं पर्यन्तं। करोतु महोदय, संस्कृतम् अहं चिन्तयामि तेलुगुभाषातः संस्कृतभाषा लिखितं सुलभमस्ति इति अहं चिन्तयामि। सत्यं सत्यं सुलभमस्ति महोदय, किन्तु संस्कृतभाषायां किं भवति, अत्र संक्षिप्तरूपेण लेखनीयं भवति। शब्दज्ञानम् अधिकम् आवश्यकम्। आम्, अत्युत्तमशब्दप्रयोगम् आवश्यकं भवति। अतः संक्षिप्तरूपेण लेखनीयं भवति। अतः एव संस्कृतमाध्यमे लेखनं किञ्चित् अभ्यासम् आवश्यकम्। आनंद कुमार महोदय, कुत्र विक्रयम् अस्ति? विक्रयणं तु नास्ति महोदय। कथं how do we get? प्राप्तव्यं तु मम समीपे एव अस्ति महोदय। कानिचन पुस्तकानि सन्ति। यदा कदा वयं मिलामः तदा भवती पठितुम् इच्छति चेत् अहं दातुं शक्नोमि, किन्तु विक्रयणं तु नास्ति महोदय। सा अपि कुक्कटपल्ली माध्यमे निवसति। आम्, अहं तु कुक्कटपल्ली मध्ये वसामि। परन्तु अहं I cannot go anywhere. गन्तुं न शक्नोति महोदय। I am not mobile. गन्तुं न शक्नोति। भवती कुत्र वसति महोदय? विवेकानंद नगर कॉलोनी। विवेकानंद नगर कुक्कटपल्ली विलेज। कुक्कटपल्ली एवं वा? कुक्कटपल्ली विवेकानंद नगर कॉलोनी। अस्तु अस्तु, मम गृहतः समीपे एव। अस्तु महोदय, अहं प्राप्स्यामि, चिन्ता नास्ति।
एकवारं तत्र आगत्य अहं दास्यामि. I'm very much blessed. Acharya अहं Prabhakarao. कृतार्थिनी अस्मि. अहं कृतार्थिनी महोदय, अस्मि. अवश्यं कृतार्थी अस्मि. अवश्यं महोदय, दास्यामि दास्यामि. सम्भाषणं तथैव करोति चेत् आगच्छति, चिन्ता मास्तु. महोदय, सम्भाषणमपि अहम् उक्तवान्. आगामि रविवासरतः अहं पुनः अस्माकं सम्भाषणाभ्यास गोष्ठीं चालयामि. कृपया आगच्छन्तु. कदा? आन्लैन् मध्ये महोदय. आन्लैन् कदा कदा? कदा? आगामि रविवासरतः 10:00 10:00 10:00 वा 11:00 वा अहं प्रेषयिष्यामि. अस्तु वार्तां प्रेषयिष्यामि. प्रेक्ष्यामि. अस्तु महोदय, धन्यवादः. अत्र सम्भाषणं कर्तुम् इच्छन्ति वा? कोऽपि विषयं नीत्वा सम्भाषणं कर्तुम् इच्छन्ति चेत् आह्वानमस्ति. अर्धघण्टा अभवत् खलु? अर्धघण्टा उपरि अभवत्. पुनः सम्पर्कं करोमि वा? एकवारं करोतु. सः आगन्तुं न शक्नोति चेत् वयं स्थगितं कुर्मः. आगच्छति चेत् भाषा सभायाम् अस्ति चेत् तथैव चिन्ता नास्ति महोदय. सम्पर्कं कर्तुं सम्यक् अस्ति वा? आं महोदय, चिन्ता नास्ति. न पृच्छन्तु. भवतः सम्भाषणमस्ति चेत् महोदय, एकवारं कृपया पृच्छन्तु, आगन्तुं शक्नोति वा न शक्नोति वा इति. सः ओम् इति उक्तवान् चेत् सम्यक् निरीक्षणं कर्तुं शक्नुमः. सः आगन्तुं न शक्नोमि इति वदति चेत् चिन्ता नास्ति. अहं शान्तिमन्त्रं गीत्वा स्थगयामः. अधिकसमयः अभवत् खलु, तत्कारणात् यदि आगच्छति चेत् इतः पर्यन्तम् आगतवन्तः. किमपि न. अहं चिन्तयामि सः सम्भाषणं करोति चेत् सः न स्वीकरोति. वयं किञ्चित् समयं दृष्ट्वा 5 निमिषं दृष्ट्वा समाप्तं कुर्मः. आं महोदय. अन्तिमसम्भाषणानि चलति स्यात् अहं चिन्तयामि. तत् कार्यक्रमे संस्कृतभारत्याः कार्यक्रमः खलु. आम् आम्. गुरुजी एव चेत् आगन्तुं न शक्नोति. సో अस्माकं మన కార్యక్రమం మీద మీ అందరి ఉద్దేశాలు ఎలా ఉన్నాయి? ఒక్కొక్కరు చెప్పండి కొంచెం. ఇలా చేయడం బాగానే ఉందా? మరి మీరందరూ పార్టిసిపేట్ చేయట్లేదు. बहु सम्यक् अस्ति महोदय, चिन्ता मास्तु. बहु सम्यक् अस्ति. అంటే నాకు అర్థం కాలేదు. వాట్ ఈస్ ద ఆబ్జెక్టివ్ ఆఫ్ దిస్ మీటింగ్? ఒకటి సనాతన ధర్మ ప్రచారము, రెండోది సంస్కృత భాష నేర్పడం, సంభాషణ నేర్పడం. ఓకే ఓకే. యు అండర్స్టాండ్ వాట్ ఐ టోల్డ్? ఎస్ అండి, అర్థమైందండి. ఒకటేమో సనాతన ధర్మ విషయాలు తెలుసుకోవడం. అవునండి. రెండోది దాని ద్వారా సంస్కృత భాష సంభాషణ అభివృద్ధి చేసుకోవటం. సంభాషణ
అంటే దాని ప్రాక్టీస్. ఓకే. అభ్యాసం కోసం అంటే మీరు సంస్కృతంలో మాట్లాడడానికి ప్రయత్నించాలి. అదే అదే అదే. ఓకే. ఏదో విధంగా అలా అది సంస్కృతం వినగా వినగా వస్తుందని. ఓకే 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 ఓకే. అవకాశాన్ని కల్పించడానికి ఈ కార్యక్రమం 2 గంటల కార్యక్రమాన్ని పెడుతున్నాం వారానికి ఒకసారి. ఓకే అండి. ఓకే. ఇంకా సంస్కృతం వచ్చిన వాళ్ళని మాట్లాడగలిగిన వాళ్ళని పిలుచుకొస్తే మీ ద్వారా మనకి వాళ్ళు గురువుల్లా పనిచేస్తారు. వాళ్ళు మాట్లాడుతుంటే మనకు వస్తుంది. అవునండి. సో సంస్కృతం మాట్లాడే వాళ్ళు ఎక్కువ రావాలి. వాళ్ళు మాట్లాడుతూ ఉంటే మిగతా వాళ్ళకి కూడా వచ్చేస్తుంది. అవునండి. నిమ్మలంగా అలవాటు అవుతుంది. అవునండి. शिवकुमार वगिराल महोदय आगतवान्। महोदय संभाषणं करोतु। निष्णातः संस्कृतभाषायां संस्कृतभारत्याः कार्यकर्ता अस्ति महोदय। शिवकुमार महोदय। हरिः ओं, नमो नमः। अहं किञ्चित् विलम्बेन आगतवान्। बहु उत्तमकार्यक्रमः। अवश्यम् अहं श्रोतुम् इच्छामि। अहं श्रोतुकामकः। अभ्यासमपि कुर्वन्तु इति आवश्यकमस्ति। आमामां, सत्यं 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 सत्यं। कार्यक्रमस्य उद्देश्यम् इति एव। आमाम्। भवान् रूपेण एतादृश कार्यक्रमाः, अनेके कार्यक्रमाः सर्वे जनाः आगच्छेयुः। वयं संस्कृतस्य, भारतस्य संस्कृतेः तथैव वर्धनं कुर्यात्। एवम्। अस्तु महोदय। आनन्दकुमारं जानाति वा? आमामाम्, आनन्दकुमार वर्यमपि अत्र दृष्टवान्। महोदय अस्ति वा? सः एव आङ्कर् अस्ति। एतत् कार्यक्रमस्य आङ्कर् रूपेण आनन्दकुमार एव कार्यं करोति। सञ्चालकः वा? अहं मम नाम इति श्रुत्वा अहम् आरम्भं कृतवान्। अहं नाममात्रेण तिष्ठामि अत्र। सर्वं कार्यं सः एव करोति। इदानीमेव आरम्भं भवति वा महोदय कार्यक्रमः? 30 कार्यक्रमाणि अभवत्। अद्य अर्धघण्टा अभवत्। आपरे महोदय कुत्रापि विग्रहः स्यात्। तत्कारणात् अस्माकं संस्कृतभारत्याः कार्यक्रमः अस्ति खलु सन्तोषमातामन्दिरे हस्तिनापुरनगरे अन्यत्र। तत्र संस्कृतभारत्याः कार्यक्रमः अस्ति अद्य। तत्कारणात् सः विग्रहः अस्ति इति चिन्तयामि। न वयम् एकं कार्यं कर्तुं शक्नुमः। अत्र अनेके संस्कृतज्ञाः सन्ति, ये संस्कृतं जानन्ति। अत्र अनेके सन्ति। रत्नं महोदय अपि अस्ति। वयं काचित् चर्चां कर्तुं शक्नुमः। भारतीय संस्कृते आचरणविषयाः के भवेयुः, वयं कुत्र कष्टम् अनुभवामः इति विषयान् वयं काचित् चर्चां कर्तुम् अपि शक्नुमः। एकः एव सम्भाषणं कर्तुं न शक्नोति, परन्तु मिलित्वा प्रश्नरूपेण, समाधानरूपेण, चर्चारूपेण उत्तमं भवेत् इति मम उद्देश्यः। अस्तु। अत्र प्रसादराव महोदय वर्धमाने अस्ति काकिनाडतः, विश्वेश्वरराव बेङ्गलूरुतः अस्ति, विश्वेश्वरराव महोदय बेङ्गलूरुतः अस्ति। ते अपि संस्कृतभाषायां सम्भाषणं कर्तुं शक्नुमः। सत्यं महोदय, अहं 3 आचार्य छात्रा भवति। आकेल प्रभाकर राव महोदय, आचार्य आनन्दकुमार महोदय, शिवकुमार उगिराल महोदय, समस्त मम पूज्य गुरुजी अस्ति। गुरवः सन्ति। मम गुरवः सन्ति। अहं भाग्यवती अस्मि। भाग्यवती अस्ति। धन्यवादः। भाग्यवती अस्मि। धन्यवादः। भाग्यवती अस्मि। धन्यवादः। धन्यवादः। अस्तु।
तथैव किञ्चित् किञ्चित् अभिवृद्धिः कर्तुं वर्धनं कर्तुम् आवश्यकं। प्रसादराव महोदय वदतु किञ्चित् शिवकुमार महोदयं अहं शिवकुमार महोदय गीताञ्जलि कलाशालायां प्रोफेसर् अस्ति, डीन् अपि अस्ति स्यात्। संस्कृतभारत्याः मुख्यकार्यकर्ता अपि अस्माभिः व्यासंस्कृत्याः मुख्य मेम्बर् अपि अस्ति, सभ्यः अपि अस्ति। विश्वेश्वरराव महोदय, प्रसादराव महोदय, शिवकुमार महोदय, आनन्दकुमार महोदय, प्रभाकर महोदय, भवान् श्लोकं किमपि लिखितवान् वा? छन्दोबद्धे अहं प्रयत्नं न कृतवान् महोदय। अहं तेलुगुभाषायां किमपि लिखितवान्, परन्तु इदानीं मम समीपे नास्ति। प्रयत्नं करणीयं, प्रयत्नं करणीयं। प्रयत्नं कर्तुं शक्नुमः, परन्तु समयं न मिलति। भवान् प्रयत्नं कर्तुं शक्यते, करणीयम् एव। भवतः समीपे ज्ञानं, संस्कृतज्ञानं सम्यक् अस्ति। सम्यक्। अहमपि शिक्षा विद्यार्थी अस्मि। न महोदय, भवान् संस्कृत कोविदा शिक्षार्थं शिक्षणं प्रशिक्षणम् अपि कुर्वन्ति एव। प्रयत्नं करोमि। अस्तु, कुर्मः। धन्यवादः। प्रशान्त मस्तिष्कम् समयम् आवश्यकं। मिलति। एतत् एलेक्षन् अनन्तरं स्यात् पुनः द्विवारमपि आगच्छति चेत् किञ्चित् प्रशान्ति भवति इति चिन्तयामि। तावत्पर्यन्तं मम मस्तिष्के प्रशान्तिः नास्ति। एतत् हिन्दूराज्यस्थापना आवश्यकमस्ति। तथैव वेदविज्ञानसमित्यां बहु सम्यक् कार्यं करोति भवान्। जर्नल् अस्ति, तथैव अस्ति, संस्कृतभाषा पाठनम् अस्ति। मम समयं चलति। किमपि प्रशान्तरीतेन स्थित्वा चिन्तित्वा लिखितुम् आवश्यकं। तत् पूर्वं लिखितवान् अहं, परन्तु इदानीं किमपि समयं न मिलति तत् विषये। स्मरणम् अस्ति चेत् एकं श्लोकं भवान् वदतु। भवतः ప్రయత్నించరా పట్టువదలగా ప్రయత్నించరా, విజయం నీ సొంతం కాదా, అపజయం నీ పాదాక్రాంతం కాదా. శతం లిఖితవాన్. स्वयमपि एकः महोदयं दत्तवान्, एकं महोदयं दत्तवान्। मम समीपे नास्ति। कुत्र स्थापितवान् सङ्गणकमध्ये द्रष्टुम् आवश्यकम्। 2012 मम कलाशाला पठनं समये अपि लिखितवान्, परन्तु इदानीं ते कथं कुत्र अस्ति अपि समये कन्नमपि लिखितवान्, चम्पकमाला, उत्पलमाला, परन्तु इदानीं प्रयत्नं करोति चेत् लिखितुं शक्नुमः। किञ्चित् प्रयत्नं करणीयम्। नान् ऋषिः कृते काव्यं। चिन्तनमपि आवश्यकं, प्रशान्त मनसि आवश्यकं। प्रयत्नं करोमि। भवान् प्रचोदनं कृतवान्, चिन्तयामि। कोऽपि प्रसादराव महोदय, भवान् अपि लिखति वा?
प्रसादराव वट्लमानी महोदय, तेलुगु वा संस्कृतं वा? महोदय, भवान् लिखितुं शक्नोति अहं वा? संस्कृतेन सम्भाषणं कर्तुम् आसक्तः। परन्तु सम्यक् सम्भाषणं करोति। न महोदय, किन्तु सम्भाषणनिमित्तम् एकं श्लोकं पठामि। पठतु महोदय। सर्ववेदान्तसिद्धान्तगोचरं तम् अगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। अहं गोविन्दं प्रणमामि। कीदृशः गोविन्दः सः? सः गोचरः। केन गोचरः? सर्ववेदान्तसिद्धान्तगोचरः। इत्युक्ते केवलं वेदान्तसिद्धान्तमथनेन विचारणेन एव वयं परमात्मं ज्ञातुं शक्नुमः। तम् अगोचरं। केन तः अगोचरः? इन्द्रियैः वयं परमात्मं न पश्यामः, द्रष्टुं न शक्नुमः। अतः सर्ववेदान्तसिद्धान्तगोचरं तम् अगोचरम् अहं प्रणतः अस्मि। गोविन्दं कीदृश गोविन्दं? परमानन्दं गोविन्दं। सः परमानन्दस्वरूपः। पुनः कीदृशः? सद्गुरुः। वयं सर्वे जानीमः श्रीकृष्णं वन्दे जगद्गुरुं। कृष्णः एव जगद्गुरुः। अतः सद्गुरुं गोविन्दं, सद्गुरुं परमानन्दं यः इन्द्रियैः अगोचरः भवति, वेदान्तविचारेण गोचरः अपि भवति। तं वयं सर्वे प्रणामः। उत्तममस्ति। दोषाः अपि न सन्ति अहं चिन्तयामि। अति उत्तमं। शिवकुमार महोदय, प्रसादराव महोदय, अति उत्तमम्। उत्तमम् अस्ति महोदय। सम्यक् भावना अस्ति। सम्यक् प्रसारणं कृतवान्, सम्यक् दर्शितवान्। अद्य कार्यक्रमः इष्टागोष्ठी अभवत्। इष्टागोष्ठी इति अपि आवश्यकमस्ति। इति मूलसूत्रम् इति अपि अस्ति। महोदय, अहमपि कानिचन सुभाषितानि वदामि वा? वदतु महोदय। अहं दर्शयामि। अहम् आन्लैन् मध्ये दर्शयित्वा अहं वदामि एकवारं। वदतु। बृहत् भाग्यमस्ति। सत्सङ्गे सत्कालक्षेपम् एव संस्कृतभाषायाम् इति मुख्यमस्ति। क्षम्यताम्, इदानीम् आगतवान् पुनः एकवारं। वीडियो प्रसादराव महोदय, वीडियो अपि दर्शयतु भवतः। शिवकुमार महोदय, प्रसादराव महोदय अपि। आमां, नमस्ते सर्वेभ्यः। इदानीं शेर् करोमि। होस्ट् कैन् शेर्। महोदय, शेर् पर्मिशन् अस्ति वा मह्यं? शेर् पर्मिशन् अहं न कर्तुं शक्नोमि। बाबू महोदय शेर् पर्मिशन् ददाति। बाबू महोदय, यदि शक्यते ददातु। शिवकुमार महोदय शेर् पर्मिशन् ददातु।
को होस्ट आमाम् आमाम् एकवारं स्क्रीन् जलमन्नं सुभाषितम् अत्र पश्यन्तु इदानीं द्रष्टुं शक्नुवन्ति वा? न स्क्रीन् न द्रष्टुं शक्नोमि। स्क्रीन् शेर् न अभवत् वा? आम् आम् महोदय। महोदय आगच्छति आगच्छति श्वः प्रयत्नं करोतु। प्रभाकर महोदय, अद्य एक महोदये प्रार्थना श्लोकम् उक्तवती। सा शङ्करं लोकशङ्करम् इति उक्तवती। बहुबाधा मह्यं बहुबाधा अभवत्। दिव्या अस्ति वा? परन्तु शङ्करमेव, परन्तु शङ्करम् उक्तवती। उच्चारण समये शङ्करं प्रथमशङ्करं सम्यक् उक्तवती, द्वितीयशङ्करं शङ्करम् उक्तवती। अर्थात् लयकारः इति चिन्तयति वा इति अहं चिन्तयामि। शङ्करं शङ्करं द्वितीयार्धं भवति वा महोदय? शङ्करं द्वितीयार्धम् अस्ति लयकारः। लयकारः अर्थात् स्वीकरोति चेत् सम्यक् एव, परन्तु अस्माकं सर्वे जनेभ्यः पठन्ति शङ्करमेव। शङ्करं लोकशङ्करं एव, परन्तु सा उक्तवती शङ्करं प्रत्येकम् उक्तवती, प्रत्येकतया उक्तवती, कारणात् ज्ञात्वा उक्तवती इति अहं चिन्तयामि। तथा न भवेत्। शङ्करस्य नाम अर्थात् लयकारः इति अर्थं नीत्वा उक्तवती वा इति अहं चिन्तयामि। अस्तु महोदय, बालिका अस्ति, अज्ञानमस्ति, चिन्ताविषयं नास्ति, किन्तु वयं सर्वे तु जानीमः अत्र शङ्करं शङ्करः इति। शं करोति इति इति वयं जानीमः। एवं वयं जानीमः चेत् अलं। सा तु अज्ञानमेव, अज्ञानात् सा अज्ञानं न महोदय, इष्टागोष्ठीरूपेण अहं वदामि तद्विषये। अस्तु अहं चिन्तयामि शङ्करः अपि किञ्चित् अध्यरूपेण सम्यक् अस्ति इति चिन्तयित्वा अहं सम्यक् स्वीकुर्मः। परन्तु लयकारः खलु, शङ्करः लयकारः स्यात्। परन्तु अहं रेकार्डिङ्ग् कुर्मः खलु, तत्कारणात् सर्वेभ्यः कथं पठति तथैव पठितुं सम्यक् भवति महोदय। अत्र एकवारं वदामः, तां वदामः, अवश्यं सूचयिष्यामि। कारणात् आगामी समये तत् विषयं सम्यक् करोति। तत्र तु बहवः अस्माकं जनाः एव सरस्वती नमस्तुभ्यम् इति वदन्ति। सरस्वती नमस्तुभ्यं, हर्षाक्षरं भवेयुः, दीर्घं नास्ति अत्र, हर्षाक्षरं भवेयुः। एवं भवति महोदय। किं सम्बोधन खलु? आं, सम्बोधन सरस्वती। तत्कारणात् ह्रस्वं कर्तुम् आवश्यकं। ह्रस्वम् आवश्यकं। प्रवेशपाठे इति वदामि सर्वदा। शिवकुमार महोदय अस्ति? महोदय कुत्र अस्ति? स्क्रीन् शेर् न आगतवत्। प्रसादराव महोदय। महोदय, भवतः अद्यतन प्रसारमस्ति खलु? एतत् पठन्तु एकवारं।
अद्यतनप्रसारं तु अत्यन्त उत्तमप्रसारम् अस्ति। प्रसारं किं प्रसारं महोदय? भवान् श्लोकप्रसारं మహోదయ ఒక నిమిషం శివకుమార్ గారు आमाम् आम् पुनः భవాన్ సిద్ధమస్తి వా? आमामाम् शेर् कर्तुं कष्टम् अस्ति, परन्तु अहम् उक्तवान् खलु। वदतु वदतु। पृथिव्यां त्रीणि रत्नानि जलमन्नं सुभाषितम्। परन्तु जने एकवार पाषाणखण्डेषु रत्नसंज्ञा विधीयते। साधारणतया जनाः सर्वे लोके त्रीणि रत्नानि सन्ति। मूढैः पाषाणखण्डेषु रत्नसंज्ञा विधीयते। मूढजनाः किं कुर्वन्ति? यत्र सुभाषितानि सन्ति तानि न श्रोतुम् इच्छन्ति। इत्युक्ते सात्विक ज्ञान दर्शनार्थं उत्तम ज्ञान वचन श्रवणार्थं श्रद्धां न प्रकटयन्ति जनाः। मूढजनाः साधारणतया समाजे एवं मूढाः न भवेम इति अत्र भावः। उत्तमं महोदय, अति उत्तमम्। धन्यवादः। तथैव अतः गीताचार्य वदति गीतायां समलोष्टास्मकाञ्चनः इति। त्रीणि रत्नानि कथं भवति महोदय? जलम् अन्नं सुभाषितम्। जलमन्नं सुभाषितम्। जलम् अन्नं सुभाषितम्। धन्यवादः। अत्र भावमस्ति, जनाः जलं स्वीकर्तुं सिद्धाः भवन्ति, अन्नं स्वीकर्तुमपि सिद्धाः भवन्ति, किन्तु सुभाषितं स्वीकर्तुं तु सिद्धाः न भवन्ति। सुभाषितं कटुः। भवान् हास्यरूपेण सम्यक्तया जोडितवान्। एवमेव महोदय अत्र। आमामाम् महोदय वदन्तु। अन्यं चिन्तनमेकं कुर्मः महोदय। तस्मै सर्वं ततः सर्वं ससर्वं सर्वतश्च सः सोऽन्तः इत्युक्ते सः अन्तः सर्वमयः नित्यं तस्मै सर्वात्मने नमः। मम नमः सर्वात्मने चतुर्थी नमः योगे चतुर्थी इत्युक्ते इति कारणात् सर्वात्मने नमः। सर्वात्मनः केन लिखितं महोदय? एतत् योगवासिष्ठ रत्नाकरे प्रायशः श्लोकः, रत्नाकरतः ये श्लोकः। उत्तमम्। तस्मै सर्वं विश्वं सर्वं अशेषे संसारे किमपि वस्तूनि सन्ति ते सर्वं परमात्मया एव सृष्टम्। अतः सर्वसम्पदाः परमात्माय एव परमात्मना सृजितानि सर्वाणि परमात्मना सृजितानि। अतः परमात्मम् अनिवेद्य वयं किमपि स्वीकुर्मः चेत् वयं स्तेनाः भवन्ति, थीव्स् भवन्ति। अतः तस्मै सर्वमपि तस्मै। सत्यं। पुनः ततः सर्वं समस्त विश्वं ततः एव निष्पन्नः।
परमात्मात् एव निष्पन्नः भवति। तस्मै सर्वं ततः सर्वं ससर्वं सः इत्युक्ते परमात्मा एव सर्वं। अतः विष्णुं विश्वं विष्णुं वषट्कारः विष्णुसहस्रनाम स्तोत्रं विश्वम् इति पदेन आरभते। सः सर्वं परमात्मा एव सर्वं ससर्वं सर्वतश्च सः सर्वतः सः। भगवद्गीतायामपि श्रीकृष्ण गीताचार्यः वदति किञ्चिदस्ति धनञ्जय प्रथमः मत्तः परतरं नान्यत् किञ्चिदस्ति महं धनञ्जय। धनञ्जय ओ धनञ्जय मत्तः ममतः परतः किञ्चिदपि नास्ति। एवं सर्वतश्च सः सर्वतः परमात्मः एव। सोऽन्तः इत्युक्ते सः अन्तः प्राणिनां सर्वेषु प्राणिषु अन्तः भवति परमात्मा। अंतरंगे भवति परमात्मा। अंतरंगे भवति अंतःकरणे भवति परमात्मा परमात्मनः परमात्मा उपस्थितः इति कारणादेव अस्माकं सर्वाणि इन्द्रियाणि कार्यं कुर्वन्ति, न तु वयं मृतः एव। सत्यम्। अतः सः अन्तः सर्वमयः सर्वं सः एव सर्वं व्याप्नोति इति सः विष्णुः। सर्वमयः नित्यं तस्मै सर्वात्मने नमः। वयं तं परमात्मं प्रार्थयामः, ध्यायामः, चिन्तयामः, विचारणं कुर्मः। एवं सर्वम्। महोदय एषः श्लोकः बहु उत्तमः। कृपया सर्वेभ्यः प्रेषयति चेत् वरम्। अहं महोदय सुलभश्लोकः परन्तु अष्टमाध्याये एकं विषयं वदामि। अष्टमाध्याये त्रयोदशश्लोके ओमित्येकाक्षरं ब्रह्म इति गीताचार्यः दत्तवान्। ओमित्येकाक्षरं ब्रह्म, ओम इति अक्षरमेव ब्रह्मशब्दम्। सो इति शब्दः अयं शब्दः एव स्वीकृत्य सन्ध्यावन्दने गायत्री मंत्र अनुष्ठानपूर्वे श्लोकमस्ति। ओमित्येकाक्षरं ब्रह्म अग्निर्देवता ब्रह्म इत्यार्षम् तथैव। सो अर्थात् उपनयनसमये सन्ध्यावन्दनकाले सर्वेभ्यः अपि इति विषयं ज्ञात्वा जीवनं कुर्वन्तु। प्रतिदिनं सन्ध्यावन्दनसमये एव ओमित्येकाक्षरं ब्रह्म नाम स्मरणं कृत्वा इति उपनयनसमये एव वयं ददामः वटोः। तत्कारणात् तत् भावम् उपनयनसमयतः आरम्भं भवति तस्य मनसि। सो तत्कारणात् तस्य जीवनं सम्यक् भवति। सो ओंकारं नित्यं मनसि स्मृत्वा जीवनं कर्तुम् आवश्यकं। तथैव सम्यक् भूसुरः भवति। तथैव विज्ञानम् ज्ञानाभिवृद्धिः भवति, तस्य ज्ञानाभिवृद्धिः भवति। तत्कारणात् सर्वेभ्यः ओंकारम् इति ब्रह्मस्वरूपम् इति ज्ञात्वा ते मनसि स्मरणं कृत्वा जीवनं कर्तुम् आवश्यकम्। अद्यतन उपनयनकार्यक्रमम् एतत् पिक्निक् कार्यक्रमं तथा अभवत्।
किञ्चित् कार्यक्रमः भवति, खादामः, तदनन्तरम् एकं सूत्रं ददामः, तस्य अभवत्। किमपि नास्ति, सञ्जाननमपि न करोति, किमपि ज्ञानमपि नास्ति, किमपि विषयं चिन्तयति नास्ति, मातापितरः अपि न जानन्ति। महोदय अत्र वधू किं ज्ञातुं शक्नोति? इति अभिवृद्धिः आवश्यकम्, इति वर्धनम् आवश्यकम्, भावानि सम्यक् प्रसारितुम् आवश्यकम्। महोदय अत्र भगवद्गीतायाम् एव ओंकारम् ओम इति ब्रह्मन् परमात्मा ब्रह्मस्य नाम अस्ति, ब्रह्मणि नाम अस्ति ओम इति। अत्र ओंकारं कृत्वा ध्यानं कुर्मः चेत् भगवत् प्राप्तिः भवति। कथं भवति? प्रप्रथमं तु भगवद्गीतायाम् एवमस्ति, एतद् विषयमस्ति। ओंकारम् उपयोगं कृत्वा ध्यानं करोतु, कृत्वा कृत्वा किं भवति? ब्रह्मलोकं प्राप्स्यते। ब्रह्मलोकं सम्प्राप्य अत्र ब्रह्मतः, अत्र ब्रह्मार्धं चतुर्मुख ब्रह्म, ब्रह्मन् नास्ति, परमात्मा नास्ति, चतुर्मुख ब्रह्मतः ज्ञानप्राप्तिर्भवति। कल्प अंतपर्यन्तं, कल्पान्तपर्यन्तं ब्रह्मलोके ब्रह्मतः ज्ञानप्राप्ति, ज्ञानं संप्राप्य तदनन्तरं परमात्मा प्राप्तुं शक्नुमः इति भगवद्गीतायां निर्दिष्टरूपेण लिखितमस्ति अत्र। अतः ओंकारं तु अत्यन्त प्रणवम्, ओंकारं तु प्रणवं परमात्मायाः परमात्मस्य नाममस्ति, संज्ञा अस्ति। मम नाम आनन्दकुमारः, परमात्मा नाम अस्ति ओंकारम् इति। अतः ओंकारध्यानं तु मोक्षप्राप्तिमार्गमेव। अतः ओंकारं तु अत्युत्तम मन्त्रमस्ति, प्रणवमन्त्रमस्ति, अत्युत्तममन्त्रमस्ति। अतः सर्वे अत्र उपनयनम् अभवत् वा नाभवत् वा इति चिन्तनं नास्ति। स्त्रियः अपि ओंकार ध्यानं कृत्वा चतुर्मुख ब्रह्मलोकं प्राप्तुं शक्नोति। तदनन्तरं परमात्मा अपि प्राप्तुं शक्नुवन्ति। सम्यक्, परन्तु यदि अष्टमाध्याये त्रयोदशश्लोके जो उक्तवन्तः तत् विषये, तत्र ओमिच्चैकाक्षरं ब्रह्म, तत् ब्रह्म परब्रह्म एव, तत् ब्रह्म चतुर्मुख ब्रह्म नास्ति। ओमिच्चैकाक्षरं ब्रह्म शब्दे किमपि उक्तवन्तः, ब्रह्म परब्रह्म एव, परब्रह्मन् ब्रह्मणेव, ब्रह्म नास्ति। ओमित्येकाक्षरं ब्रह्म सत्यं परमात्मा अस्ति, किन्तु अत्र तद्विषये एव 17 अध्याये अपि ओम तत्सत् इति उक्त्वा सत्यम् ओम कदा वदामः? प्रति वेदशब्दे ओंकारतः भवति। तत्शब्दे किमि यज्ञकार्यक्रम आरम्भे भवति। सत् प्रति वस्तूनां भवति। सत् सम्यक् अस्ति, सत्संगं, सत्कारणं, सद्विषयं, सत्। ओम तत् सत् त्रीणि वदानि भगवन्नाम स्मरण एव भवति, परब्रह्मस्वरूपमेव भवति इति 17 अध्याये उक्तवन्तः। महोदय संशयं तु नास्ति एव। एकनिमेषं महोदय, अत्र संशयं तु नास्ति एव। ओंकारं परब्रह्म, संशयं नास्ति एव। किन्तु अत्र विषयमस्ति, ओंकारम् ओम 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 इति कृत्वा ध्यानं कुर्मः चेत् ब्रह्मलोकं प्राप्स्यामः। साधना विषये भवान् उक्तवान्। आम्, अहम् इति सर्वेभ्यः वक्तुम् इच्छामि। यदि बालकः वटुतमया सह तत् विषयम् अहङ्कारम् ओङ्कारम् ओङ्कारम् इति ब्रह्मस्वरूपम् इति ज्ञातुम् इच्छति चेत् तस्य मनसि तद्भावं सम्यक् अभिवृद्धिः भवति।
सत्यं प्राथमिकतः। सो तद्भावरूपेण सम्यक् नीति मोरल् वगैरह सम्यक् भवति। सो तत्कारणात् एव तस्य हावभाव स्वभावादि सम्यक् अभिवृद्धिः भवति। सो सत्यं तत् ब्रह्मस्वरूपम् अस्माभिः अस्ति इति अस्मिन् हृदये अस्ति स्थापयितुम् आवश्यकं। तत्समये एव आत्मा अनात्मा विवेकं तत्समये एव ज्ञातुम् आवश्यकमेव। तत् निरन्तरं ज्ञातुम् आवश्यकं, निरन्तरं स्मरणम् आवश्यकं। जीवने सर्वेभ्यः किमपि कार्यं करोतु निष्कामकर्म आवश्यकं। निष्कामकर्म अर्थात् नित्यं भगवद्ध्यानम् आवश्यकं। सर्वं सः एव करोति, अहं न करोमि। अहम् इन्स्ट्रुमेण्ट् एव, एकं वस्तु एव, मध्ये परिकरणमेव। मम शरीरम् अहं परिकरणं रूपेण भगवान् ददामि। तथैव वयं वदामः कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतिस्वभावात् करोमि यच्च सकलं परस्मै श्रीमन्नारायणे समर्पयामि। अर्थात् मम शरीरं परिकरं रूपेण कार्यं करोति। भवान् एव एतत् कार्यं सर्वाणि प्रपञ्चानि चालयति, सर्वकार्याणि करोति इति बोधयति। तो तद्भावं प्राथमिकतः बालकानां दातुम् आवश्यकम्। महोदय तद्विषये अवगाहना अस्ति चेत् बालकः अन्यं न चिन्तयति। परन्तु तत् अवगाहना कः करोति? कोऽपि न ददाति तत्समये इति अहं चिन्तयामि। ओंकार विषये अहमपि किञ्चित् वक्तुम् इच्छामि। अस्माकं सर्वेषां चलवाणी संख्याः सन्ति खलु। परब्रह्मणः यदि चलवाणी संख्या अस्ति चेत् सा तु ओंकारः। यदि परब्रह्मणा सह वयं सम्भाषणं कर्तुम् इच्छामः, ओम इति वदामः चेत् संख्या भवति। अन्य विषयः अस्ति, ओम इति पदम् आ प्लस् उ प्लस् म। अकारः अत्र ब्रह्मदेवः, सृष्टिकर्ता ब्रह्मदेवः। उकारः स्थितिकर्ता विष्णुः। म अत्र लयकारः। इत्युक्ते त्रिमूर्तयः अत्र एव सन्ति। अनन्तरम् एकवारं वयम् ओंकारं वदामः, अनन्तरम् ओम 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 इति प्रत्येक ओंकाराणां मध्ये यत्र विरामः भवति तत् तु तुरीयावस्था अस्ति। तत्र एव मौनेन एव परब्रह्मन् तिष्ठति खलु। मौनेन एव परब्रह्मन् तिष्ठति। तत्र यत्र मध्ये विरामं भवति तत्र परमात्मा अस्ति इति। अत्र व्यक्तप्रपञ्चम् अस्ति, अत्र अव्यक्तप्रपञ्चम् अस्ति खलु। अव्यक्तरूपेण मौनेन परमात्मा भवति इति स्मृत्वा वयं पुनः पुनः ओंकाराणि वदामः इति। ओंकारान् वदामः इति अत्र मुख्य ओंकार उपासने एषः नियमः वर्तते। धन्यवादः महोदय। भक्तितः वयं किञ्चित् कस्यचित् आध्यात्मिकविषयस्य चर्चां कुर्मः। अद्य दुर्लभं त्रयमेव एतत्। त्रयम् एव, एतत् त्रयं दुर्लभम् एव, तद् अन्वयः। एतत् त्रयं दुर्लभम् एव अस्माकम्। एतत् त्रयं किम् इत्युक्ते
एकः मनुष्यत्वं मनुष्यः मनुष्यस्य भावः मनुष्यत्वं मनुष्यता मनुष्यत्वम् एतत् तदितप्रत्ययान्तरूपः रूपं मनुष्यत्वं मनुष्यत्वम् अनन्तरं मुमुक्षुत्वं मुमुक्षुत्वं मुमुक्षुः इत्युक्ते यः मोक्तुमिच्छति सः मुमुक्षुः भवति संसारबन्धनात् सः मोक्तुम् इच्छति मोक्तुमिच्छति सः मुमुक्षुः सन् प्रत्ययरूपः रूपं मुमुक्षुत्वं तस्य मोक्षायाः अपेक्षा भवति अनन्तरं मोक्षमिच्छति मुमुक्षुः मोक्षम् मुमुक्षुः इच्छति मुमुक्षोः भावः एव मुमुक्षुत्वं मुमुक्षुता भावार्थक तजित प्रत्यय रूपम् अनन्तरं महापुरुष संश्रयः सज्जन सांगत्यम् अति दुर्लभम् महापुरुषाणाम् आश्रयः महापुरुष संशयः एतत् त्रयं मनुष्यत्वं मुमुक्षुत्वं महापुरुष संश्रयः एतत् त्रयं दुर्लभमेव मनुष्य जन्म एव दुर्लभम् चतुरशीति लक्ष योनिषु मानव योनिषु जन्म प्राप्तमेव बहु दुर्लभः अनेक कोटि जन्मान्ते एव मनुष्य जन्म प्रायशः वयं प्राप्तुं शक्नुमः मनुष्य जन्मात् कथंचित् मनुष्य जन्म वयं प्राप्तवन्तः किन्तु तस्य सार्थकं भवति मुमुक्षुत्वेन यदा वयं मोक्ष साधन विषये सदा यततः यत्नं कुर्मः प्रयत्नं कुर्मः तदा एव मनुष्य जन्मनः सार्थकता भवति किन्तु मोक्ष साधन विषये सज्जन सांगत्यं विना गुरोः आश्रयं विना मोक्ष साधनं दुर्लभं भवति अतः अन्यत् अंशमस्ति महापुरुष संश्रयः दुर्लभं त्रयमेवैतत् मनुष्यत्वं मुमुक्षुत्वं महापुरुष संश्रयः एवं महोदय अस्तु उत्तममस्ति परन्तु एकं विषयं उक्त्वा अद्य कार्यक्रमं समाप्तं कुर्मः ज्ञानम् आवश्यकं मुमुक्षत्वम् आवश्यकं यदि ज्ञानम् आगच्छति चेत् मुमुक्षत्वम् आगच्छति ज्ञानम् आगच्छति कथम् आगच्छति कोऽपि भगवद्गीतायाम् इति उक्तवन्तः कोऽपि मनुष्यजन्म स्वीकरोति सः कर्म विना कर्म सः कार्यं सः जीवनमेव न भवति सो कर्म कर्तुम् आवश्यकमस्ति परन्तु कथं कर्म करणीयः कथं कर्म करणीयः इति अर्थात् निष्कामकर्म करणीयः तद् निष्कामकर्म कथं करणीयः सर्वकार्याणि भगवन्नाम भगवान् करोति इति मत्वा कार्यं कुर्मः अहं न करोमि भगवान् करोति भगवान् मम रूपेण कार्यं कुर्वन्ति सो मम कार्यं कथं भवामः
मम कार्यं सम्यक् सार्वजनीनकं परोपकाररूपेण कुर्मः इति मत्वा कर्मयोगमस्ति. सो कर्मयोगरूपेण अस्माभिः ज्ञानी कः भवति? ज्ञानी सहस्रकोटिना एकः भवति. रमणमहर्षि, चन्द्रशेखरेन्द्र महोदय, रामकृष्ण परमहंस, तदा कोट्रूपेण एकः द्वौ भवति. सर्वः ज्ञानी न भवति. अस्माभिः किमपि ज्ञानं भवेत्, वयं तत् स्थिति न भवति अस्माभिः, परन्तु तत् स्थिति समानं कर्तुं शक्नुमः. कथं? भवान् कार्यं करोतु. किमपि कार्यं कर्तुम् आवश्यकं सर्वे जनेभ्यः कृते, अस्माभिः, भवतः कृते, अन्यः कृते किमपि कार्यम् आवश्यकं, किमपि रूपेण वाट् धर्मार्थकाममोक्ष चतुर्विध आश्रम रूपेण किमपि कार्यम् आवश्यकं, कार्यं कुर्वन् भवान् चिन्तयतु इति अहं न करोमि, मम रूपेण भगवान् करोति इति कथं तत् भावम् आगच्छति? यदा भवान् धर्मरूपेण कार्यं करोति चेत्. सो धर्मम् आचरित्वा भगवान् मम रूपेण ये कार्यं करोति इति चिन्तित्वा भवतः जीवनं करोति चेत् तस्य जीवनं निष्कामकर्मजीवनं भवति. तो यदा निष्कामकर्मजीवनं भवति तस्य कर्म योजितं न भवति. यदा कर्मयोजनं न भवति, कर्म बैलेन्स् न भवति, कर्मशेषः न भवति. यदा निःशेषः भवति तदेव ज्ञानं. सो इति आवश्यकं. सो इति उक्त्वा अद्य वयं समाप्तं कुर्मः. महोदय, मम तु एकं भक्तेः विषये एकं वक्तुम् इच्छामि. समयः अस्ति वा? अस्तु. अत्र मूर्खो वदति विष्णाय, धीरो वदति विष्णवे, तयोः फलं तु तुल्यं हि भावग्राही जनार्दनः. अज्ञानी वदति विष्णाय, सः रामशब्दमेव जानाति, अतः विष्णुः इति पदम् उकारान्त पुंलिङ्गपदम् इति सम्यक् न जानाति. सः रामशब्दमेव. सः किं वदति? रामाय नमः यथा भवति विष्णाय नमः इति वदति, परन्तु पंडितः विष्णवे नमः इति वदति. परन्तु तयोः फलं तु तुल्यमेव प्रार्थना विषये, भक्तेः विषये. कारणं भावग्राही जनार्दनः भावग्राही अस्ति, अतः अत्र व्याकरणदोषः अस्ति, अत्र सम्यक् अस्ति, अतः फलम् अत्र न्यूनं ददामि, तत्र अधिकं ददामि इति नास्ति. तत्र भावग्राही जनार्दनः इति उत्तमश्लोकः. धन्यवादः. एतद् भावं यदा कदापि किञ्चित् दोषमस्ति चेत् तत् परिहर्तुमेव आवश्यकं. परन्तु इति सम्यक् अस्ति, कदापि भवान् वदतु वक्तुं चेत् कोऽपि सम्यक् ज्ञानं न भवति, सम्यक् भाषा न जानाति. सत्यं न अत्र इति प्रचारणं कर्तुम् अत्यन्त आवश्यकं नास्ति इति अहं चिन्तयामि. भगवान् श्रीकृष्णः भगवान् उक्तवान्, अहं यदा करोमि तदा एव सर्वे जनाः कुर्वन्ति. यदि अहम् इति सर्वं जगन्नाथमस्ति, किमपि कर्तुं न आवश्यकं, तथैव स्थित्वा प्रार्थना करोतु, आगच्छति, किमपि कार्यं कर्तुं न आवश्यकम् इति वदति चेत् कोऽपि कार्यं न करोति, अलसः. तो कर्मयोगम् इति वदति, भवान् तस्य कार्यं करोतु, कर्म करोतु, धर्मरूपेण करोतु, धर्मम् आचरित्वा करोतु.
परन्तु तत् कार्यं भवान् न करोति, भगवान् एव भवन्तः रूपेण कार्यं करोति इति मत्वा निष्कामकर्म करोति। निष्कामकर्म अर्थात् कर्मयोगम् एव। तो कर्मयोगं सम्यक् अवगाहन आवश्यकं, कर्मसिद्धान्तं सम्यक् अवगाहन आवश्यकं। परन्तु ज्ञानयोगं भक्तियोगम् इति उपकरणानि सन्ति, साधनानि सन्ति। यदा मोक्षसिद्धि कृते तस्य योगी कृते, परन्तु सामान्यजन कृते इति वक्तुं न आवश्यकम् इति अहं चिन्तयामि। सम्यक् कार्यं करोतु, धर्मरूपेण करोतु, सम्यक् सम्यक् ज्ञानं करोतु इति डिसिप्लिन् लैफ् आवश्यकम्। यदि अहं सर्वं सृजामि, सर्वं विसृजामि, अहं किमपि न जानामि, किमपि न करोमि, संन्यासमेव स्वीकरोमि, तथैव किमपि भावेन तुम करोतु, भगवान् प्राप्तिं प्राप्नोति, भगवन्तं प्राप्नोति। परन्तु यदा सम्यक् रूपेण समाजरूपेण कार्यं करोति, समाजे निवसति, तत्समये सम्यक् रूपेण डिसिप्लिन् रूपेण धर्मरूपेण कार्यं कर्तुम् आवश्यकं। तत् कार्यं परोपकाररूपेण कर्तुम् आवश्यकं। तथैव मत्वा अहं करोमि इति न मत्वा कर्तुम् आवश्यकं। निष्कामकर्म इति मुख्यसिद्धान्तमस्ति कर्मयोगेन। तथैव भगवद्गीता उक्तवन्तः इति। ज्ञानी सर्वोत्तमः अस्ति, परन्तु कर्मयोगी अहं कर्मयोगी भवतु इति अहं वदामि। किमर्थं? कर्मयोगं कर्तुं सुलभमस्ति। निष्कामकर्मयोगं कर्तुं सुलभमस्ति मानवजनाः, सामान्यजनाः। ज्ञानी भवितुम् अति दुर्लभमस्ति, अति कष्टतरमस्ति। सर्वेभ्यः कर्तुं न शक्नोति। पूर्वजन्म कर्म परिपक्वम् आवश्यकम्। यदि जन्म भवति मानवजन्म अपि किमपि सहस्राणि जन्म भवति, तथैव कर्म परिपक्वं भवेत्। सो कर्म परिपक्वं यदा किमर्थं सहस्रकोटि जन्मानन्तरमेव मानवजन्म अभवत्। इतः पूर्वजन्मनि किं किं कार्याणि वयं कृतवन्तः वयं न जानीमः। ते सर्वेभ्यः कर्म निष्कासित्वा तदनन्तरमेव भवतः मोक्षः प्राप्तिः भवति। कर्मसञ्चि खाली कर्तुम् आवश्यकम्। आगामि कर्म, संचितकर्म, प्रारब्धकर्म, आगामि कर्म भावना ज्ञातुम् आवश्यकम्। संचितकर्म कथं भवेत्? निरंतर भगवत् स्मरणेन, निरंतर ओंकार स्मरणेन संचितकर्म भवेत्। कथं निष्कासितं भवेत्। प्रारब्धकर्म अनुभवेन। रमणमहर्षि अपि तत् अनुभवं कृतवान्। अन्तसमये रमणमहर्षि अपि अनुभवं कृतवान्, प्रारब्धकर्म अनुभवं कृतवान्। तदनन्तरमेव देहं त्यक्तवान्। सो प्रारब्धकर्म अनुभवं करणीयः एव। यू कैनॉट एस्केप। सो प्रारब्धकर्म अनन्तरं परन्तु आगामि कर्म कथं न भवेत्? आगामि कर्म कृते भवान् धर्मकार्यरूपेण, परोपकाररूपेण, निष्कामकर्मरूपेण जीवनं करोतु। तथैव आगामि कर्म न भवेत्। तत्समये किं भवति? कर्म स्यूतः एम्प्टी भवति, कर्म उंडदु। तत्समये ज्ञानी प्राप्ति भवति। तदेव ज्ञानं। कर्म निष्कासनमेव ज्ञानम् आगच्छति चेत् कर्म नाशं भवति। कर्म परिपक्वं भवति चेत् ज्ञानम् आगच्छति, आत्मसाक्षात्कारं भवति इति वक्तुम् अतिसुलभमस्ति। अहम् एतत् विषयानि वदामि, परन्तु अभ्यासं कर्तुं बहु दुर्लभमस्ति। तत् अभ्यासं साधना आवश्यकं। तत् अभ्यासं कृते एव आचरण एव कर्तुम् आवश्यकम्। आचरणं कर्तुम् आवश्यकं। तत् विषये निरन्तरं चिन्तितुम् आवश्यकं,
निरन्तरं वक्तुम् आवश्यकं, निरन्तरं भावितुम् आवश्यकं। तथैव तदर्थं डिसिप्लिन्ड् लैफ् आवश्यकं। डिसिप्लिन्ड् लैफ् आवश्यकम् अस्ति चेत् तत् अभ्यासं सम्यक्। सो डिसिप्लिन्ड् लैफ् आरम्भं कुर्वन्तु इति वयं चिन्तयामः। अस्तु, अत्र स्थापयामः। अनन्तकुमार महोदय। आं महोदय, समापनं कुर्मः वा? नमः सर्वेभ्यः। महोदय, समापनं कुर्मः वा? नमः शास्त्री सर्वेभ्यः। महोदय, आं महोदय, शास्त्री महोदय, मम बि एन् नाम शास्त्री नारायण शास्त्री। BN शास्त्री महोदय, वक्तुम् इच्छन्ति वा? आं महोदय, आम्। एकं विषयं वक्तुम् इच्छामि, वदन्तु अनुज्ञा ददाति चेत्। वदन्तु महोदय, अवश्यं। इतः पूर्वं संस्कृतश्लोकान् विषये उक्तवान् किल, अतः अहम् एकं श्लोकं अस्ति मम समीपे, अहं लिखितवान्। उपसर्गाः 22 उपसर्गाः सन्ति इति वयं जानीमः। उपसर्गान् सुलभतरं स्मर्तुं श्लोकचतुष्टयम् अहं लिखितवान्। एवं अकार सप्त शब्दाश्च आकारमेकमेव च उद्वयं दुद्वयं चैव उपसर्गाश्च नित्रयः प्रापद्वयं च एकैकं विशंसु च द्विविंशतिः विपरीतं हि धातोर्धं ज्ञातुमिच्छन्ति पंडिताः। एकं विवरणमपि करोमि। अकार सप्त शब्दस्य अकार स्टार्ट विथ अकार अकार शब्दान् सप्त अति अधि अनु एतत् त्रयं तवर्ग अक्षरः अति अधि अनु। तदनन्तरम् अपि अप अभि पवर्ग अक्षराः आव। एतत् सर्वम् अकार प्रारम्भम्। अकार सप्तशब्दाश्च आकारमेकमेव च। आकार शब्दम् एकम् आङ् आङ् आ इति आङ्। उद्वयं दुद्वयं चैव उत् उद् उप द्वयम् उ प्रारम्भतः अक्षर उपसर्गः। दुद्वयं दु उपसर्गः दुर् दुस्। उद्वयं दुद्वयं चैव उपसर्गाश्च नित्रयः। नि प्रारम्भं त्रय शब्दाः नि निर् निस्। एतत् उपसर्गः। प्रपद्वयं च एकैकं द्वयं द्वे अक्षर प द्वे अक्षरः। प्रपद्वयं च एकैकं प्र इति प्रति प्र द्वे एंड प प्रारंभतः परा परि। देन विशंसु च द्विविंशतिः वि सं सु। एतत् त्रयः वि सं सु। टोटल कुल मिलकर दिस इज द्विविंशतिः। द्विविंशतिः इति द्वाविंशतिः उपसर्गाः सन्ति। सम्यक् सम्यक् उक्तवान्, सम्यक् अस्ति। अन्यरूपं द्विविंशतिः। महोदय, अद्य विलम्बः अभवत्। धन्यवादः। भवान् चिन्तयामि भवान् किमर्थं न वदन्ति इति अहं चिन्तयामि अद्य पर्यन्तम्, इदानीं पर्यन्तं। भवान् बहिः आगत्य सम्भाषणं कृतवान्, उत्तममस्ति। धन्यवादः। सो आगामि रविवासरे अपि आगच्छतु, इतोपि चर्चां कुर्मः। अस्तु, अनन्तकुमारः, समाप्तं कुर्मः। सम्यक् समयम् अधिकम् अभवत्। अस्तु, सर्वेभ्यो धन्यवादः। अत्र अद्य तु अत्युत्तम चर्चा अभवत्।
वयम् आध्यात्मिक विषयमेव ब्रह्मश्री काप्रेवर्यस्य काप्रेवर्यः न आगतवान् चेदपि वयम् उत्तमरूपेण गुरोः अनुसरणं कृत्वा आशीर्वादम् अनुसरणं कृत्वा आध्यात्मिकचिन्तनम् आध्यात्मिकश्लोकान् पठितवन्तः चर्चितवन्तः अत्युत्तमम् अभवत्। सर्वेषां प्रति नमस्कारान् व्याहरामि। अस्तु, अनन्तरं स्वस्ति श्लोकान् पठामि। आगामि रविवासरे अपि पुनः कृपया आगच्छन्तु, मिलामः। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितः ब्राह्मणाः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पौत्रिणः अधनाः सधनाः सन्तु जीवन्तु शरदां शतम् सत्यं वद धर्मं चर स्वाध्यायान्मा प्रमदः पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। अस्तु, अधुना अहं डॉक्टर बाबू महोदयं प्रार्थयामि। महोदय कृपया आगच्छन्तु। अत्र जनगणमन गीतं गायामः। बाबू महोदय कृपया आगच्छन्तु। अस्तु, सर्वेभ्यः उत्तिष्ठन्तु। जनगणमन अधिनायक जय हे भारत भाग्य विधाता पंजाब सिंधु गुजरात मराठा द्राविड़ उत्कल वंगा विंध्य हिमाचल यमुना गंगा उच्छल जलधि तरंगा तव शुभ नामे जागे तव शुभाशिष मागे गाहे तव जय गाथा जन गण मंगलदायक जय हे भारत भाग्य विधाता जय हे जय हे जय हे जय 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 हे। जय हिंद, जय हिंद, जय श्री राम, जय श्री राम। जय हिंद, जय हिंद, जय श्री राम। स्वस्ति। जय हिंद, जय श्री राम। धन्यवाद महोदय समस्त। जय श्री राम, जय हिंद।